सर्वरी प्रियाय नमः सर्वात्मकाय नमः सृष्टिकर्ते नमः देवानि कार्तिकाय नमः शिवाय नमः सिद्धि बुद्धि प्रदायकाय नमः जानताय नमः ब्रह्मचारिणे नमः अय्या అయిపోయినది అక్షంతలేశ్వరుడని భయమాతురాయ నమః మునిసుతాయ నమః భక్త విఘ్న వినాశనాయ నమః ఏకదంతాయ నమః చతుర్బాహువే నమః చతురాయ నమః శక్తి సంయుతాయ నమః లంబోదరాయ నమః కదూర్పకర్ణాయ నమః హరియే నమః బ్రహ్మ విదుత్తాయ నమః కావ్యాయ నమః గ్రహపతే నమః కామినే నమః సోమదూర్యాయ విలోచనాయ నమః पाशकुशधराय नमः जन्नाय नमः गुणाधीताय नमः जन्नज्ञाय नमः अकल्पशाय नमः स्वयं सिद्धाय नमः सिद्धार्थ सदां पूजाय नमः बीजापूर्वफलसक्ताय नमः वरदाय नमः जाताय नमः कुलवे नमः ओम द्विजप्रियाय नमः नेतभयां वीतभयाय नमः गदे नमः चक्रे नमः इच्छाप्रधुवे नमः विदाय नमः जाय नमः भक्तकराय नमः श्रीवस्तुते हरिद्राय नमः कुलत्रेनेत्राय नमः जटिलाय नमः चंद्रचूडाय नमः अमरेश्वराय नमः नागयज्ञोपवीताय नमः कालिकल्मषाय नाशनाय नमः कलिकल्मनाशनाय नमः स्थूलकण्ठाय नमः स्त्रियं स्वयंकर्ते नमः सोम घोषप्रियाय नमः वराय नमः मूलकुण्डाय नमः करण्याय नमः धीराय नमः नागशाय नमः सिद्धकाय नमः सूर्यबिल्वप्रियाय नमः कान्ताय नमः पापकारिणे नमः समदाय नमः श्रीकाराय नमः सौम्याय नमः भक्तवाञ्छन तथाकाय नमः जाताय नमः पिताय नमः कैवल्याय नमः सच्चिदानन्द विग्रहाय नमः ज्ञानिने नमः दयालुताय नमः दाताय नमः ब्रह्मद्वेष विसर्जिताय नमः प्रस्तुतैत प्रत्युत्ते दैत्य भयादाय नमः भक्तमूर्ते नमः मूर्ते नमः श्री अमूर्तमे नमः समस्त जगदाराय नमः माये नमः मूषिक वाहनाय नमः प्रमाजिताय नमः वे नमः श्रीकण्ठाय नमः विभूषणे नमः